नमस्सर्वेभ्यः। व्योमसंस्कृतपाठशालायाः लघुसिद्धान्तकौमुदी द्वितीयभागे तृतीयाध्यायस्य षष्ठः पाठः। अद्य वयं सखी शब्दस्य प्रथमा एकवचनरूपं कथं सिद्ध्यति इति पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इकारान्त पुल्लिङ्गशब्देषु सामान्यशब्दस्य हरिशब्दस्य रूपाणि कथं सिद्ध्यन्ति इति अस्माभिः दृष्टम्। जसि च इति सूत्रेण जसि परे गुणः, ह्रस्वस्य गुणः इति सूत्रेण सम्बुद्धौ गुणः, आङोनास्त्रियाम् इत्यनेन टा प्रत्ययस्य नादेशः, घेर्ङिति इति ङित्सु प्रत्ययेषु परेषु गुणः, ङसिङसोश्च इति पूर्वरूपम् एङः ङसिङसोरति परे, पुनश्च अच्चघेः इत्यनेन ङि प्रत्ययस्य औकारादेशः तेन सह अङ्गस्य अकारादेशः इत्येतानि कार्याणि विशिष्य हरिशब्दस्य भवन्ति। इदानीं वयम् एकं विशेषशब्दं पश्यामः इकारान्तेषु। सः सखी शब्दः अस्ति। यथा मया पूर्वमेव उक्तं, लघुसिद्धान्तकौमुद्याम् एकैकं वर्णं स्वीकृत्य अन्तिमवर्णं स्वीकृत्य तत्र सामान्यः कश्चित् शब्दः तस्य रूपाणि कथं सिद्ध्यन्ति इति विवरणं, ततः तत्रैव के विशेषशब्दाः भवन्ति, तेषां रूपसिद्धौ किं किं सूत्रमपेक्ष्यते इति प्रदर्श्यते। इकारान्तेषु हरिशब्दः सामान्यः, केचन विशेषशब्दाः सखीशब्दः, पतिशब्दः, कतिशब्दः, त्रिशब्दः, द्विशब्दश्च अग्रे लघुसिद्धान्तकौमुद्यां व्याख्यायते। तत्र सखीशब्दम् आदौ पश्यामः। अथ मित्रं सखा सुहृत् इति अमरकोशे विद्यते। सखा इत्युक्ते मित्रं, सुहृत् इत्यर्थः। निष्पत्तिं पश्यामः चेत् समानं ख्यायते इति सखा इति निष्पत्तिः दीयते कोशेषु। समान शब्दः अस्ति, ख्या धातुः, तस्मात् ई इति कश्चित् उणादिप्रत्ययः योज्यते। समान इत्यस्य स्थाने स इति आदेशः भवति। ख्या धातोः ई प्रत्यये कृते खि इति भवति। अत्र आकारलोपः यकारलोपश्च भवति। समानस्य स इति आदेशः भवति। ततश्च सखी इति इकारान्तं प्रातिपदिकं निष्पद्यते। कः अर्थः इति चेत् समानं ख्यायते। He who is told as an equal, or he who is always associated with somebody. Say I am there and there is somebody who is always associated with me, or who is mentioned along with me under similar circumstances. That is likely to be my friend. So Sakhi means a friend, a companion, an associate, multiple meanings. व्याकरणदृष्ट्या कः विशेषः इति चेत् सखीशब्दस्य घिसंज्ञा न भवति। शेषो घि असखी इति घिसंज्ञाविधायकसूत्रे निषेधः अस्ति। सखीशब्दस्य घिसंज्ञा न भवति। तर्हि कः अर्थः? घिसंज्ञाप्रयुक्तानि कार्याणि सखीशब्दस्य न भवन्ति। कानि तानि कार्याणि? आङोनास्त्रियां ङिति घेर्ङिति इति गुणः, घेः अच्चघेः इत्यनेन ङेः औकारादेशः घिसंज्ञकस्य अकारादेशः इति त्रीणि सूत्राणि न प्रवर्तन्ते इति एकः अंशः।
So the first point of difference between Sakhi and Hari is that any karya which is specific to a Ghi Samyaka Anga, which is these three sutras, will not apply to Sakhi. Right? So that is the first thing. But apart from that, Sakhi Shabdasyaiva Vishishtani Kanichana Karyani Vidyante. So there are also additional sutras which give a specific operation only for Sakhi Shabda. So Sakhi Shabda deviates in two ways. One is that it does not get what happens to Hari. The second is that it gets some special things which are meant only for Sakhi Shabda. Ubhayam janimah chedeva Sakhi Shabdasya sarvani rupani asmabhihi nyayante. Tatra adau सुप्रत्यये परे एव एकं विशिष्टं सूत्रमस्ति अनङ् सौ इति सप्तमाध्याये प्रथमपादे 390तमम् इदं सूत्रम् अनङ् इति प्रथमान्तं सौ इति सप्तम्यन्तं सख्युः इति षष्ठ्यन्तम् असम्बुद्धौ इति सप्तम्यन्तं च पूर्वतनसूत्रात् अनुवर्तते सख्युरसम्बुद्धौ इत्येव पूर्वतनं सूत्रमस्ति अंगाधिकारे अस्ति इदं सूत्रम् सख्युः सखिशब्दस्य इत्यर्थः स एव स्थानी असम्बुद्धौ सौ इति सप्तमी सुप्रत्यये परे सौ इति सु इत्यस्य सप्तमी विभक्तिः यथा गुरुशब्दस्य सप्तम्यां गुरौ इति भवति एवं सु इत्यस्य सप्तम्यां सौ इति भवति सुप्रत्यये परे किं भवति अनङ् इति प्रथमान्तं विधेयमस्ति आदेशः भवति विधिसूत्रमस्ति अनङ् इति आदेशः भवति अनङ् इति आदेशे अन्ते विद्यमानस्य ङकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा भवति सः लुप्यते नकारोत्तरं विद्यमानः अकारः उच्चारणार्थः अकारद्वयमस्ति अ न अ ङ इति द्वितीयः अकारः नकारोत्तरः अकारः उच्चारणार्थः तर्हि कः आदेशः अन् इति आदेशः कुत्र भवति ङित्वात् अन्तादेशः सूत्राणि स्मरामः अलोन्त्यस्य ङिच्च आदेःपरस्य अनेकाल्शित् सर्वस्य इति चत्वारि परिभाषासूत्राणि आदेशः कुत्र भवति इति निर्णेतुम् उपयुज्यते सामान्यतः अलोन्त्यस्य इत्यनेन आदेशः अन्त्यवर्णस्य भवति अनेकाल् षित् सर्वस्य इत्यनेन अनेकाल् आदेशः अस्ति चेत् सर्वादेशः भवति अत्र अन् इत्यत्र वर्णद्वयमस्ति अकारः नकारः अतः अयम् अनेकाल् अनेकाल्शित् सर्वस्य इत्यनेन सर्वादेशत्वे प्राप्ते पुनः तस्य अपवादत्वेन उच्यते ङिच् इति ङित् आदेशः अनेकाल् चेदपि अन्त्यस्यैव भवति इति सूत्रार्थः अतः ङिच् इति परिभाषाबलात् अन्त्यस्य इकारस्य सखि इत्यत्र अन्ते विद्यमानः इकारः तस्य अन् इति आदेशः भवति अनङ्सौ इति सूत्रेण सखि सुप्रत्ययः तत्र किमस्ति कीदृशः सुप्रत्ययः असम्बुद्धौ सौ परे सम्बुद्धिसंज्ञा यस्य नास्ति तादृशे सुप्रत्यये परे इत्यर्थः सम्बुद्धिः इत्युक्ते किम् एकवचनं सम्बुद्धिः सम्बोधने प्रथमायाः एकवचनं सम्बुद्धिसंज्ञं भवति सम्बोधनप्रथमा विभक्तौ सुप्रत्ययस्य सम्बुद्धिसंज्ञा अस्ति केवलप्रथमा विभक्तौ सम्बुद्धिसंज्ञा नास्ति अतः असम्बुद्धौ सौ परे प्रथमा विभक्तौ सुप्रत्यये परे सखि शब्दस्य अनङ् आदेशः भवति इकारस्य स्थाने अन् इति आदेशे कृते सखन् स् इति जायते स्मरन्तु अत्र बहूनि सोपानानि सन्ति सखि स् प्रथमे सोपाने
इकारस्य अनङ्सौ इत्यनेन अनङादेशः क्रियते। अग्रे गच्छामः। इदानीं सखन् इति स्थिते तत्र दीर्घः करणीयः। उपधा दीर्घः इत्युच्यते। उपधा दीर्घं ज्ञातुम् उपधा इत्युक्ते किम् इति अस्माभिः ज्ञातव्यं भवति। अतः इदं संज्ञासूत्रमस्ति। अलोन्त्यात् पूर्व उपधा इति सूत्रम्। अन्त्यादलः पूर्वः वर्णः उपधासंज्ञः इति सूत्रार्थः। प्रथमाध्याये प्रथमपादे पञ्चषष्टितमम् इदं सूत्रम्। अलः अन्त्यात् पूर्वः उपधा इति 4 पदानि सन्ति। अन्त्यात् इति अलः इति च पञ्चमी विभक्तिः। पूर्वः इति प्रथमा विभक्तिः। उपधा इत्यपि प्रथमा विभक्तिः। पूर्वः earlier letter, the one which is before. पूर्वशब्दः सर्वनामसंज्ञकः। तत्र वयं दृष्टवन्तः व्यवस्था। व्यवस्था इत्युक्ते स्वाभिधेयापेक्षावधिनियमो व्यवस्था। अवधिनियमः अपेक्ष्यते। पूर्वः उपधा, the earlier letter or the previous letter is called upadha. So the immediate question is previous to what? Kasmat purvaha. Tatra antyadalah purvaha. So the letter before the last al. Antyat alaha purvaha upadha samyakah bhavati. Anena upadha samya vidheyate. Upadha ityukte upantimaha varnaha. Penultimate letter. So antimaha varnaha, last letter. The letter before the last letter is called upadha. उदाहरणं पश्यामः। राम इत्यस्ति चेत् कति वर्णाः सन्ति? कति अलः सन्ति इति चेत् रेफः, आकारः, मकारः, अकारः। स्मर्तव्यम् अल् इति प्रत्याहारः अ इ उण् इत्यारभ्य हल् पर्यन्तं सर्वे वर्णाः अल् प्रत्याहारेण गृह्यन्ते। तत्र 4 अलः सन्ति। अन्त्यः अल् अस्ति अकारः। अन्त्यात् अलः पूर्वः मकारः उपधा संज्ञकः अस्ति। राम इत्यत्र उपधा वर्णः कः इति चेत् मकारः। एवं पठ् इत्यस्ति। पकारः, अकारः, ठकारः। अत्र उपधा वर्णः कः इति चेत् अकारः। ह्रस्व अकारः उपधा वर्णः अस्ति। पठ इति अकारान्तं स्वीकुर्मः चेत् पठ् इति केवलधातुः। इदानीं पठ इति विकरणसहितं वा लोट्लकाररूपं वा किमपि स्वीकुर्मः चेत् तत्र अन्त्यः अल् अस्ति अकारः। तस्मात् पूर्वः ठकारः उपधा भवति। So the letter before the last letter, it can be an ach, it can be a hal, it can be anything. There is no restriction on ach or hal or anything. The penultimate letter is called upadha. Rajan ityasti. रेफः, आकारः, जकारः, अकारः, नकारः। अत्र पुनः अकारः उपधावर्णः अस्ति। एवं मन्थ इत्यत्र पश्यामः चेत् म अ न थ। थकारः अन्तिमः अल्। ततः पूर्वः नकारः उपधावर्णः। एवञ्च अन्त्याद् अलः पूर्वः उपधासंज्ञकः भवति। किमर्थम् उपधासंज्ञा इदानीम् अस्माभिः ज्ञातव्या इति चेत् अग्रिमं सूत्रमस्ति सर्वनामस्थाने चासम्बुद्धौ इति। षष्ठाध्याये चतुर्थपादे अष्टमम् इदं सूत्रम्। नान्तस्य उपधायाः दीर्घः असम्बुद्धौ सर्वनामस्थाने इति सूत्रार्थः। सर्वनामस्थाने च असम्बुद्धौ इति अस्मिन् सूत्रे 3 पदानि सन्ति।
असम्बुद्धौ सर्वनामस्थाने इति उभयं सप्तम्यन्तम् अस्ति। न इति अनुवर्तते षष्ठ्यन्तम्, उपधायाः इत्यपि अनुवर्तते षष्ठ्यन्तम्। अङ्गाधिकारः षष्ठाध्याये चतुर्थपादे प्रथमं सूत्रमस्ति अङ्गस्य इति। अङ्गाधिकारः आरब्धः, दीर्घः इति प्रथमान्तम् अनुवर्तते, दीर्घः भवति। कस्य दीर्घः भवति? उपधायाः दीर्घः भवति। अयमेव उपधादीर्घः इति सर्वत्र व्यवह्रियते। द पेनल्टिमेट लेटर गेटिंग इलांगेटेड इज उपधा दीर्घ। कदा भवति? नः अङ्गस्य नकारान्तम् अङ्गम् अस्ति चेत्, नकारान्तस्य अङ्गस्य उपधादीर्घः भवति। कदा भवति? असम्बुद्धौ सर्वनामस्थाने परे, सर्वनामस्थानप्रत्यये परे। नकारान्तम् अङ्गम् सर्वनामस्थानप्रत्ययः। एतदर्थमेव अस्माभिः गतसप्ताहे सर्वनामस्थानं भं पदम् इति संज्ञात्रयम् अधीतम्। यथा मया उक्तम्, एताः तिस्रः अपि संज्ञाः पुनः पुनः सुबन्तप्रकरणे उपयुज्यन्ते। अतः सर्वनामस्थानम् इत्युक्ते झटिति मनसि सु औ जस् अम् औट् इति पञ्चानां प्रत्ययानां स्मरणं भवेत्। नपुंसकलिङ्गे शी इत्यस्ति, किन्तु यावता वयं पुल्लिङ्गे स्त्रीलिङ्गे स्मः, सुट् अनपुंसकस्य सर्वनामस्थानम् इत्युक्ते सुट्, सु औ जस् अम् औट्। अत्र किमस्ति? असम्बुद्धौ सर्वनामस्थाने सुप्रत्ययः प्रथमायामपि भवति, सम्बुद्धौ अपि भवति। सम्बुद्धिभिन्नः एव अत्र स्वीक्रियते। नकारान्तम् अङ्गम्, तस्मात् परः सम्बुद्धिभिन्नः सर्वनामस्थानप्रत्ययः अस्ति चेत् अङ्गस्य उपधा दीर्घः भवति इति सूत्रस्य अर्थः। अस्माकमिदानीं किमस्ति? प्रसङ्गं स्मरामः। सखी शब्दस्य प्रथमा विभक्तिः अधीयमाना अस्ति। सखी स् अनङ्सौ इति सूत्रेण सखी शब्दस्य अनङ् आदेशः कृतः। सखन् स् इत्यस्ति। इदानीं सखन् इति नकारान्तम् अङ्गम्, अग्रे सम्बुद्धिभिन्नः सर्वनामस्थानप्रत्ययः अस्ति, तर्हि उपधा दीर्घः। अत्र उपधावर्णः कः? अकारः। नकारः अन्त्यः अल्, अन्त्याद् अलः पूर्वः अकारः उपधा, तस्य अकारस्य दीर्घः भवति। सखान् स् सूत्रमस्ति सर्वनामस्थाने च असम्बुद्धौ इति। अग्रे किं भवति इति पश्यामः। इतोपि प्रक्रिया न समाप्ता। पुनरेका संज्ञा अस्माभिः ज्ञातव्या अस्ति, अपृक्तसंज्ञा। अपृक्त एकाल् प्रत्ययः इति सूत्रं प्रथमाध्यायस्य द्वितीयपादे 41 सूत्रम्। एकाल् प्रत्ययः यः सः अपृक्तसंज्ञः स्यात् इति सूत्रार्थः। अपृक्तः एकाल् प्रत्ययः इति त्रीणि पदानि सन्ति सूत्रे, त्रीण्यपि प्रथमान्तानि। एकाल् प्रत्ययः अपृक्तः भवति। अपृक्त इति संज्ञा अस्ति। अपृक्तः नाम कः इति चेत् एकाल् प्रत्ययः यस्मिन् प्रत्यये एकः अल्, एकश्चासौ अल् च इति समासः, एक एव वर्णः अस्ति। अत्र एकशब्दस्य असहायः, अन्यः कोऽपि वर्णः नास्ति, सः एक एव वर्णः अस्ति, केवलः इति चेत् तस्य प्रत्ययस्य अपृक्तसंज्ञा भवति। उदाहरणानि पश्यामः। सुप्रत्ययः अस्ति। सर्वदा स्मर्तव्यं, कति वर्णाः इति द्रष्टुम् इत्संज्ञकवर्णाः अनुबन्धवर्णानां लोपं कृत्वा अस्माभिः गणना करणीया। यथा सु इति प्रत्ययः
उकारस्य इत्संज्ञा लोपः भवति चेत् स् इति प्रत्ययः सः अपृक्तः। किमर्थम्? एक एव अल् सकारः एव अस्ति, अतः सुप्रत्ययः सर्वदापि अपृक्त एव। कदापि सुप्रत्यये एकस्माद् अधिकः वर्णः न भवति, अतः स् इत्यस्य अपृक्तसंज्ञा भवति। कदाचित् किं भवति, प्रत्यये एकाधिकाः वर्णाः भवन्ति, तेषां लोपः भवति। इत्संज्ञालोपः न, अन्येन केनचित् सूत्रेण लोपः भवति, तदा एक एव वर्णः शिष्यते चेदपि तस्य अपृक्तसंज्ञा भवति। उदाहरणं वयं तिङन्तेषु पश्यामः। तिप् इति प्रत्ययः अस्ति। पठति, गच्छति, वदति इत्यादिषु ति इति यः अस्ति सः प्रत्ययः, तिङ् प्रत्ययः। तत्र वर्णद्वयमस्ति, तकारः इकारः, अतः सः अपृक्तः न। किन्तु लङ्लकारे किं भवति, इतश्च इति सूत्रमस्ति, इकारस्य लोपः भवति। तदा किं शिष्यते, अपठत्, अगच्छत्, त् इति केवलः तकारः भवति। सः इदानीम् एकाल् प्रत्ययः, अतः अपृक्तसंज्ञा भवति। अपृक्तः इत्युक्ते किं? बहु सरलम्, एकाल् प्रत्ययः। यस्मिन् प्रत्यये एक एव वर्णः अस्ति, सः प्रत्ययः अपृक्तसंज्ञकः भवति। किमर्थम् अपृक्तसंज्ञा इति चेत् अग्रिमसूत्रे तस्याः संज्ञायाः उपयोगः भवति। हल् ज्ञाभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रम्। षष्ठाध्याये प्रथमपादे अष्टषष्टितमं सूत्रम्। This is probably one of the most frequently used sutras in the Subanta Prakarana. Just like we have Sasajushoruhu, Kharvasanayor Visarjaniyaha, which apply in so many cases, similarly this is a sutra which applies widely across the Subanta Prakarana. We are getting introduced to it now, but this is not specific to Sakhi Shabda. Sakhi Shabdasya Vishishya Nasti. Subanta Prakarane बहुधा उपयुज्यमानम् इदं सूत्रमस्ति, अतः कृपया सूत्रं सूत्रार्थं च स्मरन्तु। हल् ज्ञाभ्यः दीर्घात् सूतिसि अपृक्तं हल् इति पञ्चपदानि सन्ति सूत्रे। लोपः इति अनुवर्तते। लोपः भवति। कस्य लोपः? अपृक्तस्य हलः। अपृक्तप्रत्ययः अस्ति, तस्य यः हल् वर्णः, तस्य लोपः भवति। सर्वेषां प्रत्ययानां न, अपि तु त्रयाणां प्रत्ययानां। सु, ति, सि एते त्रयः प्रत्ययाः यदा अपृक्तसंज्ञकाः सन्ति, तदा तेषां हल् वर्णस्य लोपः भवति इति सूत्रार्थः। विधिसूत्रमस्ति, प्रत्ययलोपः अनेन विधीयते। कदा भवति लोपः इति चेत् हल् ज्ञाभ्यः दीर्घात् इति पञ्चम्यन्तम् अस्ति। दीर्घात् इति विशेषणं भवति। हल्, ङी, आप् इति त्रयः सन्ति। तत्र ङी, आप् इत्येतयोः दीर्घात् इति विशेषणं भवति। सु, ति, सि किम् इदम् इति चेत् त्रयः प्रत्ययाः सन्ति। सु इति अस्माकं सुप् प्रत्याहारस्य प्रथमः प्रत्ययः। स्वौजस् इत्यत्र प्रथमैकवचनप्रत्ययः सु इति। तत्र उकारः अनुनासिकः, उपदेशयजनुनासिक इत् इत्यनेन तस्य लोपे कृते स् इति सर्वदा अपृक्तः हल् भवति। अग्रे ति
इत्यस्ति ति इति तिङ् प्रत्ययः तिङ् प्रत्यये प्रथमः तिप्तस्झि इत्यत्र ति इति प्रत्ययः तत्र वस्तुतः इकारस्य इत्संज्ञा नास्ति तकारः इकारः वर्णद्वयमस्ति किन्तु इतश्च इति सूत्रेण इकारलोपः भवति कदा भवति इत्यादि विचारः अधुना मास्तु यदा तिङन्तप्रकरणं प्रविशामः तदा जानीमः लङ् लिङ् लुङ् इत्यादिषु लकारेषु इकारस्य लोपः भवति इकारलोपे कृते त् इति शिष्यते सः अपृक्त हल् भवति यदा इकारस्य लोपः भवति तदा तस्य अपृक्तसंज्ञा भवति एवमेव सि इति तिङ् प्रत्ययः तिप्तस्झि सिप् इति मध्यमपुरुषे एकवचनप्रत्ययः पठसि गच्छसि वदसि इत्यादिषु यः प्रत्ययः श्रूयते सः सि प्रत्ययः तत्रापि समानसूत्रेण इकारस्य लोपे कृते स् इति अपृक्तप्रत्ययः भवति अतः अनेन सूत्रेण किमुच्यते एते त्रयः प्रत्ययाः यदा अपृक्तसंज्ञकाः भवन्ति तदा तेषां लोपः स् त् स् एतेषां लोपः भवति कदा अङ्गं हल् ङि आबन्तम् अस्ति चेत् इति अङ्गस्य नियमः अस्ति एकैकशः वयं पश्यामः हलन्तम् अङ्गम् अङ्गं हलन्तम् अस्ति चेत् तस्मात् परः सुप्रत्ययः अस्ति चेत् तत्र प्रत्ययस्य लोपः भवति अस्य बहूनि उदाहरणानि भवन्ति यः कोऽपि हलन्तशब्दः भवतु मरुत् स् इति स्थिते मरुत् इति हलन्तम् अङ्गं सुप्रत्ययस्य लोपे मरुत् इत्येव रूपम् वाच् शब्दः अस्ति तस्मात् सुप्रत्यये कृते अनेन सूत्रेण हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सुलोपे कृते वाच् इति शिष्यते ततः अन्यानि कार्याणि भवन्ति इदानीं किमर्थम् अस्माभिः इदं दृश्यते इति चेत् सखान् इत्यस्ति सखिशब्दस्य अनगादेशः कृतः ततः उपधा दीर्घः कृतः सखान् इति हलन्तम् अङ्गमस्ति तस्मात् परस्य सुप्रत्ययस्य लोपे सखान् इति भवति एवञ्च हलन्तम् अङ्गं तस्मात् परस्य सुप्रत्ययस्य उदाहरणं सर्वेषु हलन्तशब्देषु भवति अजन्तशब्देषु अपि एतादृश आदेशः अस्ति चेत् सखान् इत्यत्र अनङ् आदेशः कृतः तत्र अस्य उदाहरणं लभ्यते अङ्गं हलन्तम् अस्ति चेत् तस्मात् परस्य अपृक्तस्य सूतिसि इत्यस्य लोपः भवति ङी आप् इत्यस्ति इदम् उभयमपि पूर्वं दृष्टमेव नूतनं नास्ति ङी इति त्रयाणां स्त्रीप्रत्ययानां सामान्येन ग्रहणम् ङीप् ङीष् ङीन् इति दीर्घञन्तम् अङ्गम् अस्ति चेत् ङी प्रत्ययान्तम् अङ्गं तत्र दीर्घवर्णः अन्ते अस्ति चेत् तस्मात् परस्य सुप्रत्ययस्य लोपः भवति नदी शब्दः अस्ति सुप्रत्ययः दीर्घञन्तम् अङ्गमस्ति तस्मात् परस्य सुप्रत्ययस्य लोपे नदी गौरी स् अत्रापि सुप्रत्ययस्य लोपे गौरी सर्वेषु ईकारान्तस्त्रीलिङ्गशब्देषु नदी नद्यौ नद्यः गौरी गौर्यौ गौर्यः कूपी कूप्यौ कूप्यः कुत्रापि तत्र सुप्रत्ययः न श्रूयते प्रातिपदिकं यदस्ति नदी इति तदेव प्रथमाविभक्तौ एकवचनान्ते भवति किमर्थम् इति चेत् इदं सूत्रं कारणं दीर्घञन्तम् अङ्गमस्ति चेत् तस्मात् परस्य सुप्रत्ययस्य लोपः भवति एवमेव आकारान्तशब्देषु आप् इत्युक्ते टाप् डाप् चाप् इति त्रयः स्त्रीप्रत्ययाः इदमुभयमपि ज्ञाप्रातिपदिकात् इति सूत्रे अधीतं स्मरन्तु
दीर्घ आबन्तम् अङ्गमस्ति तस्मात् परस्य सुप्रत्ययस्य लोपः भवति। रमा स रमा, सीमा स सीमा, सर्वत्रापि प्रत्ययस्य लोपः अनेन सूत्रेण हल्-ञाभ्यो दीर्घात् सुतिस्य प्रक्तं हल् इत्यनेन। एतावता अस्माभिः किं दृष्टम्? अङ्गस्य प्रभेदत्रयम् उच्यते। हलन्तं, दीर्घञ्यन्तं, दीर्घ आबन्तम् इति। एतेभ्यः परस्य सु ति सि इति अपृक्तहलः लोपः भवति इति दृष्टम्। वयं सुबन्तप्रकरणे स्मः, अतः सु इत्यस्य उदाहरणानि दृष्टानि अस्माभिः। अङ्गम् एतस्मात् भिन्नमस्ति चेत् हलन्तं नास्ति, दीर्घञ्यन्तं नास्ति, दीर्घ आबन्तं नास्ति चेत् सुप्रत्ययस्य लोपः न भवति। उदाहरणम् एतावता दृष्टमस्ति पूर्वमेव। विश्वपाः इति। विश्वपा इति आकारान्त पुल्लिङ्गशब्दः। तत्र आकारः कथम् आगतः? पा इति धातुः अस्ति, धातोः आकारः। आबन्तः नास्ति। आप् इत्युक्ते स्त्रीप्रत्ययः, अत्र स्त्रीप्रत्ययः नास्ति। विश्वपा इति पा धातोः आकारः। हलन्तं नास्ति, आबन्तं नास्ति, ञन्तं नास्ति इत्यतः सुलोपः न भवति। लोपः न भवति चेत् ससजुषोरुः खरवसानयोर्विसर्जनीयः, विश्वपाः इति भवति। एवम् ऊकारान्तेषु वधूशब्दः अस्ति। तत्र वधूः वध्वौ वध्वः इत्येव रूपम्। विसर्गः श्रूयते, सुलोपः नास्ति। किमर्थम्? ञन्तम् आबन्तम् अस्ति चेदेव लोपः विहितः। ऊ प्रत्ययः ङि आप् एतेषु नान्तर्भवति, अतः लोपः न भवति। एवमेव प्राप्तविद्यः इत्यस्ति बहुव्रीहिसमासः। प्राप्ता विद्या येन सह इति समासः। अत्र प्राप्तविद्या इति स्थिते ह्रस्वः भवति। तत्र अन्यत् सूत्रमस्ति, गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः। इदानीं प्राप्तविद्य इति समस्तपदमस्ति। अत्र विद्य इति आबन्तमस्ति, किन्तु दीर्घ आबन्तं नास्ति। अत एव सूत्रे दीर्घात् इति उच्यते। अत्र विद्याशब्दः आबन्तः, एकदेशविकृतम् अनन्यवत्। यथा जरा जर एतयोः भेदः नास्ति इति उक्तं, विद्या विद्य समानमेव, आबन्तमेव। किन्तु अस्मिन् सूत्रे किमुच्यते? दीर्घात् आबन्तात् इति उच्यते। दीर्घः नास्ति इत्यतः प्राप्तविद्यः इत्यत्र लोपः न भवति। सकारस्य ऋत्वं विसर्गः श्रूयते। एवमेव निष्कौशाम्बिः इति समासः। कौशाम्ब्याः निष्क्रान्तः इति प्रादि तत्पुरुष समासः। अत्र कौशाम्बी इति ञन्तं पदम्, अत्रापि ह्रस्वः भवति। ह्रस्वे कृते सुलोपः न भवति। अतएव ह्रस्वान्ताः ये शब्दाः पुल्लिङ्गे वा स्त्रीलिङ्गे वा, रामः, विश्वपाः, हरिः, सुधीः, मतिः, धेनुः, गुरुः, सर्वत्रापि विसर्गः श्रूयते। ह्रस्वस्वरः अस्ति चेत् सुलोपः न भवति। दीर्घः भवेत्। ङी प्रत्यय ङीष्, ङीप् ङीष् ङीन्, ङी प्रत्ययान्तम् आप् प्रत्ययान्तं वा भवेत्, तदा सुलोपः भवति। हलन्तमस्ति चेत् तदापि सुलोपः भवति। सुबन्तप्रकरणे सुलोपः एव अस्माकं प्रधानं लक्ष्यं भवति। तिङन्तप्रकरणे अपि अस्य सूत्रस्य प्रवृत्तिः अस्ति। यथा भृ धातोः लङ्लकारे अबिभर् त् इति भवति। अत्र हलन्तम् अङ्गं त् इति अपृक्तप्रत्ययः,
तस्य लोपे कृते अबिभर् इति भवति। एवं भिद् धातोः लङ्लकारे अभिनद् इत्यस्मात् सि प्रत्ययः, इकारलोपे स् इति अपृक्तप्रत्ययः, तत्र अनेन सूत्रेण अपृक्तहलः लोपे अभिनद् इति भवति। We are not going into detail of these tinganta examples. So we will see that because to get to this stage, abhibhar or abhinad, we need a lot of sutras. All those are new sutras. We don't need them now. Okay, so please forget this. For now, the sutra gives lopa for 3 pratyayas, su, ti and si. But right now, we can safely ignore the ti and si part. We don't need it for the current context. All we need for the current Subanta Prakarana is sulopa. Su pratyaya gets deleted. When does it get deleted? In 3 contexts. One is anga is halanta. Second is anga is dirghanyanta. The third one is anga is dirgha abanta. So nyanta and abanta we will mostly see in strilingas, akaranta strilingas and ikaranta strilingas. So in all of them the supratyaya gets deleted by this sutra, and whenever the anga is halanta, the pratipadika itself may be halanta, or because of some adesha it becomes halanta. In any case, by this sutra, the supratyaya is deleted. So please don't be scared. The sutra is long, and please don't get into thinking why dirghat, why hal, why aprakta and so on. All those are not needed for this stage. Yes, the sutra has a lot of thinking. So if you go to Kaumudi, if you go to further texts, there is a dalakritya for each part of it. Why should he say dirghat? Why should he say hal? Why should he say apraktam, etc.? Please don't ask those questions in this class. We are not getting there. The only thing we need to understand for now, remember, we are beginners. So what we need to know now is where to delete the supratyaya. That is all. And where to delete it? 3 cases. Anga is halanta, anga is dirghanyanta, or the anga is dirgha abanta. That is halanta, ikaranta and akaranta. There are some finer points which again we will see later. For now, etavata alam. Angam halantam, ikarantam, akarantam va asti chet, tasmat parasya supratyayasya lopah bhavati. Asmakam prasange kim jatam, sakhi shabdah, tasya prathama vibhaktau ekavachane supratyayah kratah, anang sau iti sutrena anang adeshah kratah, sakhan s, tatah sarvanamasthane cha asambuddhau ityanena upadha dirghah kratah, nakarantam angam asti chet supratyaye pare upadha dirghah bhavati, sakhan s iti jatam. Idanim sakhan iti halantam asti, atah halyabhyo dirghat sutisya praktam hal ityanena sulope krite sakhan iti jatam. Adhuna itopi ekam antimam sopanam asti, nalopah pratipadikāntasya iti. Prayah idam sutram परिचितमेव स्यात् विशिष्य एतस्मात् पूर्वम् असिद्ध फंडामेंटल्स ऑफ असिद्धत्व इति यत् पाठितं तत्र बहुधा अस्य सूत्रस्य विचारः कृतः। सरलमेव सूत्रं प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य नस्य लोपः। प्रातिपदिक न इति अत्र सूत्रार्थे विशेषः अस्ति। न इत्यपि षष्ठ्यन्तं पृथक् पदं, प्रातिपदिक इत्यपि षष्ठ्यन्तं पृथक् पदम् इति स्वीक्रियते।
द्रष्टुं तु पदद्वयम् इव भाति न लोपः प्रातिपदिकान्तस्य इति वस्तुतः तत्र चत्वारि पदानि सन्ति न इति लुप्तषष्ठीकं भिन्नं पदम् so na is shashthyanta the pratyaya is not heard but based on vyakhyanas we understand that it is shashthi it is a separate word similarly pratipadika is a separate word in shashthi nasya pratipadikasya ityarthah antasya ityapi asti lopaha iti prathama padasya ityadhikarah asti पुनः अत्रापि किमर्थम् एवं व्याख्यानम् इत्यादि वयं प्रौढग्रन्थेषु ज्ञातुं शक्नुमः इदानीं तु सूत्रार्थः एव अपेक्ष्यते प्रातिपदिकसंज्ञकं यत् पदम् इदं न लोपविधायकं सूत्रमस्ति अनेन सूत्रेण नकारस्य लोपः विधीयते कदा नकारस्य लोपः भवति नकारान्तं प्रातिपदिकं भवेत् तस्य प्रातिपदिकस्य पदसंज्ञा अपि भवेत् प्रातिपदिकसंज्ञा पदसंज्ञा उभयमपि नकारान्तस्य भागस्य अस्ति चेत् तत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः भवति कदा एवं भवितुमर्हति यदा प्रत्ययस्य लोपः भवति यथा इदानीं सखान् स् इति आसीत् सुबन्तत्वात् सुप्तिङन्तं पदम् इत्यनेन पदसंज्ञा आसीत् हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सुप्रत्ययस्य लोपे कृते प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन पदसंज्ञा अस्ति कस्य अस्ति सखान् इत्यस्य अस्ति तत् प्रातिपदिकमपि अस्ति अतः तत्र प्रातिपदिकसंज्ञकं यत् पदम् तदन्तस्य नस्य लोपः इत्यनेन नकारस्य लोपः भवति सखान् स् अत्र हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सुप्रत्ययस्य लोपः सुलोपे कृते सखान् इति नकारान्तः प्रातिपदिकभागः स्मर्तव्यम् आदौ सखी इति प्रातिपदिकम् ततः इकारस्य अनङ् आदेशे कृते सखन् इति प्रातिपदिकम् remember that property of pratipadika gets transferred by sthanivad adesho analvidhau even though the adesha is done it still retains the attribute of the pratipadika you have sakhi whatever modification you do in that it will still have the pratipadika samya originally we had arthavad adhatura pratyaya pratipadikam or krutadhita samasascha the pratipadika samya once sakhi gets pratipadika samya that samya will get transferred even though you are doing a series of modifications so initially sakhi was pratipadika then we replaced ikara by an so sakhan is now the pratipadika then we did an upadha dirgha sakhan is now the pratipadika once we delete the supratyaya the pratipadika sakhan also gets padasamya because of pratyaya lope pratyaya lakshanam even though the pratyaya is gone by pratyaya lakshana now sakhan is a pada which is also a pratipadika that is what is needed for this sutra pratipadika samyakam yat padam tadantasya nasya lopaha nakarasya lope sakha iti rupam siddhyati tadeva antimam rupam so finally we have arrived at the prathama vibhakti ekavasananta form we will see the full prakriya once sakhi shabdat supratyayah adau anangsau iti sutrena ikarasya sthane an iti adeshah sakhan s सर्वनामस्थाने च असम्बुद्धौ नान्तस्य उपधायाः दीर्घः स्यात् असम्बुद्धौ सौपरे इत्यनेन उपधादीर्घे कृते सखान् स् हलन्तमस्ति
हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सुप्रत्ययस्य लोपे कृते सखान् इति भवति। इदानीं नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपे कृते सखा इति रूपम्। Friendship is difficult. To maintain friendship, to make a friend and to keep a friend is tough. So the Shabda Sakha derivation is also, I wouldn't say tough, it is lengthy. It's basically that we are getting introduced to newer sutras. Among these, please remember, only one of these sutras is specific to Sakhi Shabda, Anang Sau. So this is the sutra which operates only for Sakhi. The other three are general sutras. It is like a chain reaction. Okay, once you do the Anang Adesha, it sets in motion a chain of events. All the others are general sutras. But since we are studying Subandha Prakarana for the first time, we have to learn many new sutras to derive Sakha. Please don't be worried or scared. So as we go on all these sutras, we will keep applying again and again and again. So we will remember them. Atra kleshaha prathamavaram satyam bahuni sutrani santi. Tadapi atra upadha iti jnatum upadha samnya sutram. Apriktam iti jnatum aprikta samnya sutram. Evam bahuni nutana sutrani asmin pathe asmabhihi adhitani. किन्तु तत्र भीतेः कारणं नास्ति। पुनः पुनः द्वित्रवारम् अभ्यासं कुर्मः चेत् सरलतया आगच्छति। अद्यतनपाठस्य सारांशं पश्यामः। संज्ञासूत्रद्वयम् अधीतम्। उपधा अपृक्तः। अलोन्त्यात् पूर्व उपधा। अन्त्यात् अलः पूर्वः वर्णः उपधासंज्ञः भवति। एकाल् प्रत्ययः यस्मिन् प्रत्यये एक एव वर्णः अस्ति सः अपृक्तसंज्ञः भवति। एवं कानिचन सामान्यकार्याणि दृष्टानि। अर्थात् केवलं सखी शब्दस्य इति न, सर्वत्र एते नियमाः सन्ति चेत् इमानि सूत्राणि प्रवर्तन्ते। सर्वनामस्थाने च असम्बुद्धौ इत्यनेन नान्तस्य अङ्गस्य उपधा दीर्घः भवति। एतदपि सर्वत्र भवति। राजन् इत्यत्र राजा इति, ब्रह्मन् इत्यत्र ब्रह्मा इति बहुषु स्थलेषु अस्य प्रवृत्तिः भवति। हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन अङ्गं हलन्तं दीर्घज्ञाबन्तं वा अस्ति चेत् सुप्रत्ययस्य लोपः भवति। इदमपि बहुत्र मरुत्, गौरी, रमा एवं बहुत्र अस्य सूत्रस्य प्रवृत्तिः भवति। तृतीयमस्ति नलोपः प्रातिपदिकान्तस्य इति। नान्तस्य प्रातिपदिकसंज्ञकस्य पदस्य नकारलोपः भवति। सखी शब्दस्य विशिष्टं कार्यं तु एकमेव। अनङ् सौ सुप्रत्यये परे, असम्बुद्धौ सुप्रत्यये परे सखी शब्दस्य अनङादेशः भवति। अनङादेशे कृते पूर्वम् उक्तानि सामान्यकार्याणि उपधादीर्घः, सुलोपः, नलोपः इति क्रमेण भवति। अन्ते सखा इति रूपं सिद्ध्यति। मूलं पठामः। अनङ् सौ सख्युरङ्गस्य अनङादेशः असम्बुद्धौ सौ। अलोन्त्यात् पूर्व उपधा। अन्त्यादलः पूर्वः वर्णः उपधासंज्ञः। सर्वनामस्थाने च असम्बुद्धौ नान्तस्य उपधायाः दीर्घः असम्बुद्धौ सर्वनामस्थाने। अपृक्त एकाल् प्रत्ययः। एकाल् प्रत्ययः यः सः अपृक्तसंज्ञः स्यात्। हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल्। हलन्तात् परं दीर्घौ यौ ज्ञापौ तदन्ताच्च परं सु ति सि इत्येतद् अपृक्तं हल् लुप्यते। नलोपः प्रातिपदिकान्तस्य प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य नस्य लोपः सखा।
अग्रिमपाठे वयं सखिशब्दस्य अन्यानि रूपाणि चतुर्थी विभक्तिपर्यन्तं पठामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्।